ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಾಖ್ಯಾಯಾಂ ಮಾಲಿಕಾಯಾಂ ಅದ್ಯತನ ಶ್ಲೋಕಃ ಅತ್ರ ಯುಷ್ಮಾಕಂ ಪುರತಃ ವಿದ್ಯತೆ. ಅಶ್ವತ್ಥಾಮಾ ಬಲಿರ್ವ್ಯಾಸಃ ಹನುಮಾಂಶ್ಚ ವಿಭೀಷಣಃ ಕೃಪಃ ಪರಶುರಾಮಶ್ಚ ಸಪ್ತೈತೆ ಚಿರಜೀವಿನಃ. एतस्य श्लोकस्य पदच्छेदः एवमस्ति. अश्वत्थामा बलिः व्यासः हनुमान् च विभीषणः कृपः परशुरामः च सप्त एते चिरजीविनः. अर्थानुगुणम् अन्वयं पश्यामः. अश्वत्थामा बलिः व्यासः हनुमान् विभीषणः च कृपः परशुरामः च एते सप्त चिरजीविनः. अत्र सप्त श्रेष्ठानां देवतुल्यानां महात्मनां नामानि सन्ति. ये च चिरञ्जीविनः अथवा चिरजीविनः इति प्रख्याताः भवन्ति. ते भगवतः अनुग्रहं प्राप्य सदापि अत्रैव निवसन्ति इति प्रथा अस्ति. तेषां नामस्मरणात् वयमपि पुण्यं प्राप्स्यामः इति धिया एतादृशश्लोकानां स्मरणं वयं कुर्मः. तर्हि के ते सप्त चिरजीविनः इत्यस्य उत्तररूपेण अत्र एतानि नामानि सन्ति. प्रप्रथमम् अश्वत्थामा. अश्वत्थामा द्रोणस्य पुत्रः आसीत्. सोऽपि दैवानुग्रहं प्राप्य चिरजीवी अभवत्. द्वितीयः बलिः. बलिचक्रवर्ती इति ख्यातः महान् दानी, सः द्वितीयः. अनन्तरं व्यासः. सत्यवती सुतः वेदव्यासः अपि चिरजीवी वर्तते. हनुमान् आञ्जनेयः श्रीरामस्य परमभक्तः, सः अपि चिरजीवी. ततः विभीषणः, यश्च रावणस्य भ्राता आसीत्, सोऽपि परमभक्तः आसीत् विष्णोः श्रीरामस्य. अतः सोऽपि चिरजीवी अभवत्. एवमेव कृपाचार्यः अस्ति, सोऽपि चिरजीवी. पुनश्च परशुरामः भार्गवरामः इति प्रख्यातः, सोऽपि चिरजीवी वर्तते. एवं सप्त चिरजीविनः भवन्ति. तेषां नाम्नां स्मरणात् वयमपि प्रेरिताः, अनुगृहीताः च भवेम इति धिया अयं श्लोकः रचितः विद्यते. एषः श्लोकः अनुष्टुप् छन्दसि रचितः. एकवारं गायाम. अश्वत्थामा बलिर्व्यासः हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः. एतस्य श्लोकस्य पठनाभ्यासं कुर्वन्तु. पुनरपि एतादृशं श्लोकं स्वीकृत्य आगमिष्यामि. तावत्पर्यन्तं शुभमस्तु. धन्यवादः.